एकादशस्कन्धः अथ सप्तदशोऽध्यायः 17th chapter from श्लोका 1। उद्धव उवाच यस्त्वया विहितः पूर्वम् धर्मः त्वद्भक्तिलक्षणः वर्णाश्रमाचारवताम् सर्वेषां द्विपदामपि यथानुष्ठीयमानेन त्वयि भक्तिर्नृणां भवेत् स्वधर्मेणारविन्दाक्ष तत्समाख्यातुमर्हसि किल महाबाहो धर्मं परमकं प्रभो यत्तेन हंसरूपेण ब्रह्मणे अव्याथ माधव इदानीं सुमहता कालेनामित्रकर्षण न प्रायो भविता मर्त्यलोके प्रागनुशासितः कर्ता विता नान्यो धर्मस्याच्युत ते भुवि सभायामपि वैरिञ्च्यां यत्र मूर्तिधरा कलाः
कर्तावित्रा प्रवक्त्रा च भवता मधुसूदन कर्तावित्रा प्रवक्त्रा च भवता मधुसूदन कर्तावित्रा प्रवक्त्रा च भवता मधुसूदन यस्ते महीतले देव विनष्टं कः प्रवक्ष्यति यस्ते महीतले देव विनष्टं कः प्रवक्ष्यति यस्ते महीतले देव विनष्टं कः प्रवक्ष्यति कर्तावित्रा प्रवक्त्रा च भवता मधुसूदन यस्ते महीतले देव विनष्टं कः प्रवक्ष्यति तत्त्वं नः सर्वधर्मज्ञ धर्मः त्वद्भक्तिलक्षणः यथा यस्य विधीयेत तथा वर्णय मे प्रभो श्रीशुक उवाच इत्थं स्वभृत्य मुख्येन पृष्टः स भगवान् हरिः प्रीतक्षेमाय मर्त्यानां धर्माणाः सनातनाम् श्रीभगवानुवाच धर्म्य एष तव प्रश्नो नैश्रेयसकरो नृणाम् वर्णाश्रमाचारवतां तम् उद्धव निबोध मे आदौ कृतयुगे वर्णो नृणां हंस इति स्मृतः कृत्या प्रजा जात्या तस्मात् कृतयुगं विदुः वेदः प्रणव एवाग्रे धर्मोऽहं वृषरूपधृक्
तपोनिष्ठां सम्मा मुक्तकिल्बिषाः उपासते तपोनिष्ठां सम्मा मुक्तकिल्बिषाः वेदः प्रणवये भाद्रे धर्मोऽहं विजरूपसे उपासते तपोनिष्ठां सम्मा मुक्तकिल्बिषाः त्रेतामुखे महाभागप्राणान्मे हृदयात्रये त्रेतामुखे महाभागप्राणान्मे हृदयात्रये त्रेतामुखे महाभागप्राणान्मे हृदयात्रये विद्या प्रादुरभूतस्याहमासं त्रिवृण्मखः अहमासं त्रिवृण्मखः विपक्षत्रियविच्छूद्रामुखबाहूरुपादजाः वैराजात् पुरुषान् जाताय आत्माचारलक्षणाः गृहाश्रमो जघनतो ब्रह्मचर्यं हृदो मम पक्षस्थानाद्वने वासो न्यासशीर्षनि संस्थितः वर्णानामाश्रमाणां च जन्मभूमि अनुसारिणीः आसन् प्रकृतयो नृणां नीचैर्नीचोत्तमोत्तमाः शमोदमस्तपः शौचं सन्तोषक्षान्तिरार्जवम् मद्भक्ति
भक्तिश्च दया सत्यं ब्रह्म प्रकृतयः पिबाः भक्तिश्च दया सत्यं ब्रह्म प्रकृतयस्तिमाः भक्तिश्च दया सत्यं ब्रह्म प्रकृतयस्तिमाः समोपमश्च शोचं सन्तोषशान्तिराजवम् मद्भक्तिश्च दया सत्यं ब्रह्म प्रकृतयस्तिमाः तेजो बलं धृतिः शौर्यं तितिक्षौदार्यमुद्यमः तेजोबलं धृतिः शौर्यं तितिक्षौदार्यमुद्यमः तेजोबलं धृतिः शौर्यं तितिक्षौदार्यमुद्यमः धैर्यं ब्रह्मण्यतैश्वर्यं क्षत्रः प्रकृतयस्पिबाः धैर्यं ब्रह्मण्यतैश्वर्यं प्रकृतयस्तिमाः धैर्यं ब्रह्मण्यतैश्वर्यं प्रकृतयस्तिमाः तेजोबलं धृतिः शौर्यं तितिक्षौदार्यमुद्यमः धैर्यं ब्रह्मण्यतैश्वर्यं प्रकृतयस्तिमाः आस्तिक्यं दाननिष्ठा च दम्भो ब्रह्मसेवनम् आस्तिक्यं दाननिष्ठा च दम्भो ब्रह्मसेवनम् अतुष्टिरर्थोपचयैः वैश्यः प्रकृतयः पिबाः शुश्रूषणं द्विजगवान् देवानां चाप्यमायया शरणं विजगवान् देवानां चाप्यमायया शुश्रूषणं विजगवान् देवानां चाप्यमायया तत्र लब्धेन सन्तोषः शूद्रः प्रकृतयः पिबाः तत्र लब्धेन सन्तोषः शूद्रः प्रकृतयस्तिमाः तत्र लब्धेन सन्तोषः शूद्रः प्रकृतयस्तिमाः शुश्रूषणं विजगवान् देवानां चाप्यमायया तत्र लब्धेन सन्तोषः शूद्रः प्रकृतयस्तिमाः अशौचमनृतं स्तेयं नास्तिक्यं शुष्कविग्रहः अशौचमनृतं स्तेयं नास्तिक्यं शुष्कविग्रहः अशौचमनृतं स्तेयं नास्तिक्यं शुष्कविग्रहः कामक्रोधश्च दर्शश्च स्वभावोऽन्तेव सायिनाम् कामक्रोधश्च दर्शश्च स्वभावोऽन्तेव सायिनाम् कामक्रोधश्च दर्शश्च स्वभावोऽन्तेव सायिनाम् अशौचमनृतं स्तेयं नास्तिक्यं शुष्कविग्रहः कामक्रोधश्च दर्शश्च स्वभावोऽन्तेव सायिनाम् अहिंसा सत्यमस्तेयं न कामक्रोधलोभता अहिंसा सत्यमस्तेयमकामक्रोधलोभता अहिंसा सत्यमस्तेयमकामक्रोधलोभता भूतप्रिय इतेह च धर्मोऽयं सार्ववर्णिकः अहिंसा सत्यमस्तेयं अकामक्रोधलोभता इतेय
प्राप्यनुपूर्वा जन्मोपनयनं द्विजः वसन् गुरुकुले दन्तः ब्रह्माधीत चाहुतः एकलाजिनदण्डाक्ष ब्रह्मसूत्रकमण्डलून् यतिलोदौ तदद्मासो रक्तपीठः कुशान् ददत् दानभोजन होमेषु जपोच्चारे च वाग्यतः न चिन्ध्यान्न करोमानि कष्टोपस्थगतान्यपि स्नानभोजन होमेषु जपोच्चारे च वाग्यतः हेतो नाम किरे जातु ब्रह्मव्रतधर स्वयम् अवकीर्णेव गाह्याप्सु यथा स्युः त्रिपदिं जपेत् अग्नि अर्काचार्य गोविप्र गुरु वृद्ध सुरान् शुचिः समाहित उपासीत सन्ध्ये च यदवाग्जपन् आचार्यं मां विजानीया नाम मन्येत कर्हिचित् आचार्यं मां विजानीया नाम मन्येत कर्हिचित् आचार्यं मां विजानीया नाम मन्येत कर्हिचित् न मत्स्य बुद्ध्या सूयेत सर्वदेवमयो गुरुः आचार्यं मां विजानीया नाम मन्येत
सायं प्रातरुपानीय भैक्ष्यं तस्मै निवेदयेत् प्रातरुपानीय भैक्ष्यं तस्मै निवेदयेत् सायं प्रातरुपानीय भैक्ष्यं तस्मै निवेदयेत् यच्चान्यदपि अनुज्ञातम् उपयुञ्जीत संयतः यत्सान्यदपि प्रातरुपानीय भैक्ष्यं तस्मै निवेदयेत् यत्सान्यदपि अनुज्ञातमुपयुञ्जीत शुश्रूषमान आचार्यं सदोपासीत नीचवत् श्रोषमानाचार्यं सदोपासीतनीचवत् शुश्रूषमान आचार्यं सदोपासीतनीचवत् यानशय्यासनस्थानैः नातिदूरे कृताञ्जलिः शुश्रूषमान आचार्यं सदोपासीतनीचवत् एवं वृत्तो गुरुकुले वसेद्भोगविवर्जितः विद्या समाप्यते यावद्बिभ्रद्व्रतमखण्डितम् श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः जीवनस्मरणं गोविन्दा गोविन्दा நான் எங்க இருக்கேன்னு தெரியுமா?